नृत्याभिनिवेशार्थं सकेशात् सस्तः सत्रिजायाशामिति उक्तम् नृत्यं परिरम्भिता तासां शोभमः कर्णेति अन्यथा पूर्वोक्तं नृत्येन शान्तानां पुनर्नृत्यम् अनुचितमेव स्यात् नवारसालं कर्णेन उपलभ्य स्थापनेन तस्याः पात्रेण चाटुयार्थं तत्सहित अलकः भ्रमरः इव रसपातर तेषां विट्टकः अलङ्करणरूपं स्थानम् एतादृशो कपलो तत्र यो धर्मः अंतरोद्गत श्रमजनक जलम नृत्याभिनिवेशेन जातम तै कृत्वा वक्रे क्षीर लौकिकी काचि संपन्न यथा मुक्ताभिमण्डितं भवति कपोलद्वयम् अनेन सुक्लेशम् निवारितं ताभिः स भगवतः नृत्ये अनुभावकस्य भवति स्वतः क्रीडा निवृत्तिरनेन सुतः गोप्य इति च भगवता एव तासाम् एव त्वं न स्वतः इति ज्ञापितम् अतः भगवता समयं यथा यथा भगवान् नृत्यति तथा यथा असि नृत्यति एवं पादोभूते रसे अत्यंत गमनार्थं साक्षात् काम शास्त्र उक्त चेष्टा निर्वति एवमिति आलिंगनाद यत् निरूपित एवमेव रसोद्गमनार्थं परिसंग आलिंगनम ततः कराभिमर्श ततः तद अवयवसु भगवत् हस्तस्पर्श ततः स्निग्धे क्षणां भावो गारित उदाम विलास अमर्यादा भोग ततः हास्यानि पूर्ण मनोरथानामेव परिसंगादि यह सातां सर्वेषु मम पाकृतिभिः कथं रेम तथा रमेश इति रमया ईश सर्वतः तासु रमा भगवत् आज्ञा निविष्टा तथापि अधिष्ठान योग्या इति व्रज सुंदरवीरिति मनो आत्माराम कथम एता अभिरेमे लक्ष्मीस्तु ब्रह्मानंद इति रमणम् उचितम् अपि एतः सा आवेशे अनुचितः